येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं स्मृतानि निगमः वाक्यकारं व्याकरणसिद्धान्तकौमुदी वयम् आरम्भं कुर्मः। क्रिप्रत्ययप्रकरणे गतदिवसे वयं सर्वत्र लोहितादिकदन्ते इति सूत्रपर्यन्तं वयं दृष्टवन्तः। इदानीम् अग्रे गच्छामः। अग्रिमं सूत्रमस्ति कौरव्यमाण्डूकाभ्यां च इति अग्रिमं सूत्रम्। कौरव्यमाण्डूकाभ्यां च तत्र शब्दद्वयं स्फ इति प्रत्ययः तत्र विधीयते। स्फ प्रत्ययविधायकं सूत्रम्। तत्र के शब्दाः? कौरव्यशब्दः, माण्डूकशब्दः इति शब्दद्वयम्। एतयोः तत्र शब्दयोः स्फ प्रत्ययः विधीयते। तत्र पश्यामः, सूत्रार्थं पश्यामः। तत्र प्रथमं तु कौरव्यमाण्डूकाभ्यां च इति अस्ति। कौरव्यमाण्डूकाभ्याम् इति पञ्चमी द्विवचनं, च इति तत्र अव्ययम्। पूर्वसूत्रात् तत्र इदं प्राचां स्फस्तद्धित इति सूत्रं वयं पठितवन्तः। तस्मात् स्फ इति तत्र अनुवर्तते। प्रत्ययः परश्च आद्युदात्तश्च ज्ञाप्रातिपदिकात् इति अधिकारः, स्त्रियाम् इति अधिकारः, अनुपसर्जनात् इति तत्र अधिकारः। एवम् अधिकारपदानि सन्ति। तत्र किम् अस्ति? स्फ प्रत्ययः विधीयते। कौरव्य, माण्डूक इत्येताभ्यां शब्दाभ्यां स्त्रियां स्फ प्रत्ययः भवति इति अस्ति। स्फ प्रत्ययः भवति। अयमपि प्रत्ययः एवं स्त्रीत्वमेव द्योतयति, परन्तु तदनन्तरं पुनः वयं जानीमः षिद्गौरादिभ्यश्च इति सूत्रेण तत्र तत्र ङीप् प्रत्ययः भवति इति नियमः। तद्वयं प्राजां स्फ तद्धितः इत्यत्र वयं दृष्टवन्तः, वयं तत्र पठितवन्तः, वयं जानीमः। तर्हि कौरव्यशब्दः, माण्डूकशब्दः इत्येताभ्यां तत्र किं भवति इति उक्तं? तत्र स्फ इति प्रत्ययः भवति इति उक्तम्। तर्हि अत्र पुनरपि एकं वाक्यं तत्र दत्तमस्ति कौमुद्यां। किमस्ति? क्रमेण टाप् ङीषोरपवातः इति उक्तं। साक्षात् तत्र टाप् प्रत्ययः क्रमेण इत्युक्ते कौरव्यशब्दात् टाप् निषेधः अपवादः, माण्डूकशब्दात् ङीषः अपवादः इति तत्र विवरणे दत्तमस्ति। टाप् ङीषोरपवादः, ङीष् भवति तदनन्तरं भवति, तत्र टाप् ङीषोरपवादः इति अस्ति। तेन तत्र कश्चन विषयः ईषन्मात्रं चर्चनीयः अस्ति। तत्र कौरव्य इति शब्दः
सामान्यतः वयं पश्यामः चेत् यञन्तशब्दः इव दृश्यते। यदि यञन्तशब्दः एषः अस्ति चेत् तिष्ठाणञ् इति सूत्रेण तत्र ञीप् प्रत्ययः भवति। तर्हि तिष्ठाणञ् इति सूत्रेण ञीप् भवति चेत् तत्र मम एतदस्ति, तत्र ञीशोरपवादः इति न भवति, ञीपः अपवादः इति अस्ति। तत्र तिष्ठाणञ् इति ञीप् भवितुम् अर्हति। तत्र क्रमेण टाप् ञीशोरपवादः इति मुद्रणे दृश्यते। अहं न जानामि भवतां पुस्तके कथमस्ति इति। वस्तुतः ञीप् माण्डूक इत्यत्र तु जातित्वादेव ङीष् प्राप्नोति खलु। तद् भवति, जातिरस्त्रीविषयाद् अयोपदात् इति तत्र ङीष् भवितुम् अर्हति। परन्तु तिष्ठाणञ् इति तत्र अण्णन्तशब्दः अस्ति खलु, तत्र माण्डूकशब्दः अण्णन्तशब्दः अस्ति इति कृत्वा ङीपु भवितुम् अर्हति। तत्र गोत्रञ्चरणैः सह इति जातिवाचकत्वं भवति इति कृत्वा जातेरस्त्रीविषयाद् अयोपदात् इति ङीष् अपि भवितुम् अर्हति। परन्तु ङीप् भवितुम् अर्हति। प्रत्ययः खलु, ढक् च मण्डूकादित्य। एवं तत्र तर्हि एतस्य सर्वस्य अपवादः अत्र अस्ति, अयं विषयः। तर्हि प्रश्नः एषः, टाप् इति तत्र कथं भवितुम् अर्हति इति कश्चन संशयः। तेन कारणेन तत्र विशेषतया सूत्रं पुनः दत्तमस्ति, कुर्वादिभ्यो ण्यः इति सूत्रं तत्र विशेषतया तत्र उल्लिखितमस्ति। किमर्थम् इत्युक्ते तत्र वस्तुतः कौरव्यशब्दः यञ्प्रत्ययान्तः नास्ति। कौरव्यशब्दः यञ्प्रत्ययान्तः नास्ति। कौरव्यशब्दः ण्यप्रत्ययान्तः शब्दः अस्ति इति तत्र दर्शयति आचार्यः। तत्र कुर्वादिभ्यो ण्यः इति सूत्रेण, कुर्वादिभ्यो ण्यः इति सूत्रेण तत्र किं भवति, कुरोः अपत्यं स्त्री, कुरोः अपत्यं स्त्री इत्यर्थे तत्र कुरोः अपत्यं स्त्री इत्यर्थे कुरुशब्दात् कुर्वादिभ्यो ण्यः इति सूत्रेण ण्यप्रत्ययः भवति। ण्यप्रत्ययः भवति, णकारस्य इत् भवति। तर्हि कथं भवति, तत्र कुरुशब्दः ण्यप्रत्ययः, कुरु इति शब्दः प्रक्रिया एवं भवति। ण्यप्रत्ययः, ण्यप्रत्यये णकारस्य इत्संज्ञालोपः भवति। तर्हि कुरु या इति भवति। कुरु या इति भवति चेत् तत्र आदिवृद्धिः भवति। आदिवृद्धिः भवति चेत् कौरु कौरु इति भवति। तदनन्तरं यप् प्रत्ययः भवति। तर्हि पुनः आदिवृद्धि, आदिवृद्धि अनन्तरम् ओर्गुणः इति सूत्रेण गुणः भवति। ओर्गुणः इति, तर्हि कौरो इति भवति, या भवति। तदनन्तरं पुनः अवादेशः, वान्दोयि प्रत्यये वयं जानीमः। तत्र अवादेशः भवति वान्तोयि प्रत्यये, यकार प्रत्यये परे, यकारे परे, यादि प्रत्यये परे इति अस्ति खलु। तर्हि किं भवति, कौरव्य इति भवति, ओकारस्य स्थाने अवादेशः। तर्हि एवं कौरव्य इति भवति। तर्हि अयं शब्दः, इदं प्रातिपदिकं ण्यप्रत्ययान्त प्रातिपदिकम् अस्ति। ण्यप्रत्ययान्त प्रातिपदिकम् अस्ति कौरव्य इति। तर्हि कौरव्य इति भवति चेत् अजाद्यतश् टाप् इति सूत्रेण अत्र टाप् भवितुम् अर्हति, अत्र टाप् भवितुम् अर्हति। परन्तु आचार्यः अत्र अनेन सूत्रेण ष्फ प्रत्ययः अपवादरूपेण अत्र ष्फ इति प्रत्ययः तत्र विहितः, ष्फ इति भवति। तर्हि किं भवति, कौरव्य ष्फ इति भवति। कौरव्य ष्फ इति स्थिते तत्र किं भवति, अग्रे तत्र अवादेशः, तत्र अजाद्यतश् टाप् इति टाप् भवितुम् अर्हति। तर्हि अत्र एवं इदानीं वयं जानीमः तत्र किं भवति, आयन आदेशः भवति खलु। आयन आदेशः, ष्फ षकारस्य संज्ञालोपः, फ इति प्रत्ययस्य, तस्य स्थाने आयन आदेशः। तर्हि कौरव्य आयन इति भवति। यस्य चेत् अकारलोपः, तर्हि कौरव्यायन
इति भवति। कौरव्यायन इति शब्दः भवति। कौरव्यायन शब्दात् तत्र वयं जानीमः षिद्गौरादिभ्यश्च इति सूत्रेण तत्र किं भवति षिद्गौरादिभ्यश्च इति सूत्रेण ङीप् प्रत्ययः भवति ङीषु प्रत्ययः भवति। ङीषु प्रत्ययः भवति चेत् तत्र किम् इ इति अवशिष्येत। ङीष् इति प्रत्ययः भवन्तः तद् नोट् कृत्वा स्थापयन्तु। ङीष् इति प्रत्ययः भवति। तर्हि कौरव्यायन कौरव्यायन इ कौरव्यायनी इति भवति खलु। कौरव्यायनी इति भवति नकारस्य तत्र णत्वे कौरव्यायनी इति प्रातिपदिकं भवति। किं भवति कौरव्यायणी इति शब्दः भवति। तत्र कौरव्यायणी इति भवति इति प्रातिपदिकं भवति। तस्मात् सुप्रत्यये कौरव्यायणी इति शब्दः भवति प्रथम एकवचने। इति एकं। तदेव कुर्वादिभ्यो ण्यः इति तत्र सूत्रं दत्तं। कुर्वादिगणपठितशब्देभ्यः तत्र अपत्यार्थे ण्यप्रत्ययः भवति इति तस्य आशयः। अग्रिमं तत्र अस्ति। अग्रिमः शब्दः अस्ति माण्डूकायनी इति शब्दः। माण्डूकायनी इति शब्दः एषः शब्दः माण्डूकायनी इति शब्दः भवति। तत्र ठक् प्रत्ययान्तः शब्दः ठक् च मण्डूकात् इति सूत्रं। ठक् च मण्डूकात् इति तत्र सूत्रमस्ति। ठक् च मण्डूकात् इति सूत्रेण तत्र किं भवति ठक् प्रत्ययः भवति। तत्र मण्डूकस्य अपत्यं स्त्री। मण्डूकः नाम कश्चन ऋषिविशेषः। कस्यचित् ऋषेः नाम अस्ति मण्डूकः इति। मण्डूको नाम कश्चन ऋषिः तस्य अपत्यम् इत्यर्थे मण्डूकस्य अपत्यं स्त्री। मण्डूकस्य अपत्यं स्त्री इत्यर्थे तत्र ठक् च मण्डूकात् इति सूत्रेण तत्र अण् प्रत्ययान्तः शब्दः एषः। ठक् च भवति परन्तु अत्र अण्। तत्र ठक् च इति अण् अपि भवति ठक् अपि भवति। तर्हि तत्र एवं भवति अण् प्रत्ययान्तः शब्दः। तर्हि मण्डूक अण् मण्डूक इति भवति। मण्डूक शब्दः तस्मात् अण् प्रत्ययः। अण् प्रत्ययः भवति चेत् तत्र मण्डूक इति शब्दः निष्पद्यते। माण्डूक इति भवति आदिवृद्धि भवति खलु। माण्डूक इति तद्धिते श्वचामादेः इति आदिवृद्धि। आदिवृद्धि भवति। तर्हि माण्डूक इति भवति। माण्डूक शब्दः माण्डूक माण्डूक इति भवति। तत्र यस्य चेति आकारः माण्डूक शब्दात् इदानीं पूर्वोक्त प्रकारेण अत्रापि किं भवितुमर्हति। वस्तुतः अकारान्त शब्दः अण् प्रत्ययान्तः तिष्ठाणञ् द्वयसच् मात्रच् इति सूत्रेण तत्र ङीप् प्रत्ययः भवितुमर्हति इति एकः विषयः। गोत्रं च चरणैः सह इति जातिलक्षणानुसारं तत्र इतोपि अग्रे एकं सूत्रं स्त्रीप्रत्ययप्रकरणे अस्ति। जातेर् अस्त्रीविषयात् अयोपधात् इति एकं सूत्रमस्ति। तद् वयम् अग्रे पठामः। जातेर् अस्त्रीविषयात् अयोपधात् इति तत्र सूत्रेण तत्र किं भवति ङीष् प्रत्ययः अपि भवितुमर्हति। ङीष् प्रत्ययः अपि भवितुमर्हति। तर्हि तस्य अपवादरूपेण अत्र अनेन सूत्रेण ष्ठ प्रत्ययः विधीयते। तर्हि तत्र माण्डूक ष्ठ इति भवति। माण्डूक ष्ठ इति भवति चेत् तत्र पुनः ष्ठ इति षकारस्य लोपः। षकारस्य लोपे सति तत्र पुनः तस्य भकारस्य स्थाने आयनेयीनीयः इति सूत्रेण आयन आदेशः। अनन्तरं यस्य चेत् आकारलोपे तत्र किं भवति किं रूपं भवति माण्डूकायन
इति भवति माण्डूकायन इति शब्दः तत्र माण्डूकायन इति भवति माण्डूकायन शब्दात् षिद्गौरादिभ्यश्च इति सूत्रेण पुनः ङीष् प्रत्ययः भवति ङीष् प्रत्ययः भवति चेत् माण्डूकायन इ यस्यति च इति पुनः अकारलोपः माण्डूकायनी इति भवति माण्डूकायनी इति भवति तस्मात् पुनः किं भवति सुप्रत्ययः एवं माण्डूकायनी इति शब्दः निष्पद्यते तर्हि एवमेवम् उदाहरणद्वयं कौरव्यायणी इति पुरोः अपत्यं स्त्री अनन्तरं पुनः किं भवति मण्डूकस्य अपत्यं स्त्री इत्यर्थे माण्डूकायनी इति शब्दः च अत्र निष्पादितः इति तावदेव तत्र वक्तव्यमस्ति तदनन्तरं वयम् अग्रे गच्छामः तत्र तस्मिन्नेव अस्मिन्नेव प्रकरणे एकं वार्तिकमपि अस्ति आसुरेरुपसंख्यानम् इति आसुरेरुपसंख्यानम् आसुरी इति शब्दः आसुरी इति शब्दादपि ष्फस्य उपसंख्यानम् इति अस्ति ष्फस्य उपसंख्यानम् इति तस्य आशयः इत्युक्ते तत्र किमस्ति ष्फस्य इति उपसंख्यानं कर्तव्यम् आसुरशब्दाद् आसुरी शब्दादपि ष्फ प्रत्ययः भवति इति तस्य आशयः आसुरी शब्दादपि ष्फ प्रत्ययः भवति तत्र आसुरी इति शब्दः तत्र असुरस्य अपत्यं स्त्री इति विग्रहः इञ् प्रत्ययान्तः शब्दः अत इञ् इति इञ् प्रत्ययान्तः शब्दः इञ् प्रत्ययान्तः यस्य इति च इति अकारलोपः भवति आसुरी इति भवति तस्मात् ष्फ प्रत्ययः भवति तत्र असुरशब्दः मूलशब्दः असुर इति शब्दः असुरशब्दात् मूलशब्दः असुर असुरशब्दात् कः प्रत्ययः अत इञ् इति सूत्रेण तत्र इञ् प्रत्ययः भवति इञ् प्रत्ययः भवति चेत् तत्र इ इति भवति असुर इञ् इति प्रत्ययः मूलतः प्रत्ययः एवमस्ति इञ् प्रत्ययः अत इञ् इति सूत्रेण इञ् प्रत्ययः भवति तस्मात् पुनः असुरशब्दात् असुर इ इति भवति असुर इति भवति चेत् आदिवृद्धि भवति तद्धिते श्वचामातेः असुर इति भवति तदनन्तरं पुनः यस्य इति च इति अकारलोपे आसुरि इति शब्दः आसुरि इति शब्दः आसुरी इति शब्दात् पुनः एवमेवं पूर्वोक्तप्रकारेण तत्र किं भवति अनेन वार्तिकेन तत्र ष्फ इति प्रत्ययः भवति ष्फ इति प्रत्ययः भवति चेत् तत्र किं भवति आसुरी ष्फ आसुरी ष्फ इति स्थिते फकारस्य पुनः पूर्वोक्तप्रकारेण आयन आदेशः यस्य इति च इति अकारलोपः इकारलोपः तर्हि आसुर आयन मिलित्वा आसुरायनी इति भवति आसुरायनी इति भवति आसुरायण तत्र आसुरायन शब्दः तस्मात् किं भवति षिद्गौरादिभ्यश्च इति ङीष् प्रत्ययः तत्र आसुरायनी इति शब्दः भवति तस्मात् पुनः नकारस्य नत्वं भवति नकारस्य नत्वं भवति चेत् आसुरायणी इति भवति तत्र आसुरायणी इति प्रातिपदिकं भवति तस्मात् सुप्रत्ययः आसुरायणी इति वार्तिकम् आसुरेरुपसंख्यानम् इति वार्तिकं तत्र आसुरेरुपसंख्यानम् इति तत्र वार्तिकमस्ति राइट वयम् अग्रे गच्छामः एतावदेव तत्र विवरणमस्ति एतेन सह एतत् सूत्रं सम्पन्नं कौरव्य माण्डूकाभ्यां च इति
अग्रिमं सूत्रमस्ति वयसि प्रथमे इति अग्रिमं सूत्रं नीपु प्रत्यय विधायकं सूत्रं वयसि प्रथमे इति प्रथमे वयसि इति अन्वयः प्रथमे वयसि अदन्तात् स्त्रियां नीप् स्यात् इति सूत्रार्थः वयसि प्रथमे इत्यस्य एवं विवरणमस्ति तर्हि तत्र कौरव्यमण्डूकाभ्यां च इति सूत्र उत्तरं तत्र इदं सूत्रं वयसि प्रथमे इति वयसि इति तत्र एकं पदं प्रथमे इति द्वितीयं पदं तत्र वयसि इति सप्तमी एकवचनं प्रथमे इति सप्तमी एकवचनं तत्र ङीप् इति अनुवर्तते ऋण्येभ्यो ङीप् इति सूत्रात् ङीप् इति अनुवर्तते स्त्रियाम् अनुपसर्जनात् इति अधिकारद्वये अन्य सर्वं यथा पूर्वं तत्र वयः वयः इति शब्दः अस्ति वयसि प्रथमे इति अस्ति वयः इत्युक्ते किमस्ति वयः नाम कालकृतशरीरावस्था यौवनादिः बाल्यं कौमारम् इत्यादि इत्यादि यद्भवति स वयः इत्युच्यते अत्र अत्र कालकृतशरीरावस्था यौवनादिः वयः इति अस्ति तर्हि प्रथमे वयसि तत्र कुमार तत्र कुत्रचित् प्रथम इति कौमारम् इति एव अस्ति बाल्यं कौमारम् इति कौमारं बाल्यम् इति कुत्रचित् दृश्यते परन्तु सामान्यतः त्रिधा कौमारं यौवनं वार्धक्यम् इति अवस्थात्रयं वयोवस्थात्रयं यदा वयं यदा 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 तत्र बहु कुत्रचित् चतुर्विधमपि अस्ति यदा यदा मनुस्मृतौ वयं बाल्ये किं वदति पिता रक्षति कौमारे मा भर्ता रक्षति यौवने पुत्रस्तु स्थविरे भावे न स्त्री स्वातन्त्र्यमर्हति इत्यादि इत्यादि किमपि अस्ति तत्र तु त्रिधा दृश्यते परन्तु कुत्रचित् अस्ति आद्ये वयसि नाधीतं द्वितीये नार्जितं धनं तृतीयेन तपस्तप्तं चतुर्थे किं करिष्यति इति एकः श्लोकः अपि अस्ति एतद् बहु प्रसिद्ध भर्तृहरेः इति मन्ये तत्र एकः सुभाषितमस्ति आद्ये वयसि नाधीतं तत्र चतुरावस्था अस्ति तत्र किमस्ति आद्ये वयसि नाधीतम् इति बाल्यं द्वितीयेन अर्जितं धनं तृतीयेन तपस्तप्तं तदनन्तरं पुनः चतुर्थे किं करिष्यति इत्यपि अस्ति तर्हि तत्र त्रयमस्ति तत्र कौमारमिति प्रथमे वयसि यत् प्रातिपदिकं श्रुत्या वर्तते ततः स्त्रियां ङीप् प्रत्ययः भवति इति कः वदति यदा काशिकावृत्तौ तत्र एवमस्ति प्रथमे वयसि यत् प्रातिपदिकं वयोद्योतक प्रातिपदिकम् इत्यर्थः कारणं प्राणिनां कालकृतावस्था विशेषः वयः इति बालमनोरमा तत्र अस्ति बालमनोरमायाम् अस्ति प्राणिनां कालकृतावस्था विशेषः वयः तच्च कौमारं यौवनं वार्धकं चेति त्रिधा इति अस्ति एतत् सर्वं मया उक्तं तत् सर्वम् अत्र दत्तमस्ति यदा एतत् सर्वं पश्यतु एतत् सर्वम् अत्र दृश्यते पश्यतु चतुर्विधं वयः इत्यन्ये आद्ये वयसि नाधीतं द्वितीयेनार्जितं धनं तृतीयेन तपस्तप्तं चतुर्थे किं करिष्यति इति दर्शनात् तत्र प्रथमे वयसि इत्यनन्तरं विद्यमानात् इत्यर्थः तत्र कुमार इति शब्दः तत्र पश्यतु प्रथमवयोवाचिनः अदन्तात् स्त्रियां ङीप् स्यात् इति सूत्रार्थः प्रथमवयोवाचिनः इत्युक्ते कौमार प्रथमवयः नाम कौमारं कौमारवयोवाचिनः कौमारार्थं सूचयति इति तादृश ये शब्दाः भवन्ति तेभ्यः शब्देभ्यः अदन्तात् अकारान्त शब्देभ्यः प्रथमवयोवाचिनः अदन्त शब्दाः अकारान्त शब्दाः तर्हि अजाद्यदष्टाप् इत्यस्य अपवादः अस्ति एषः कारणं सर्वेभ्यः अकारान्त शब्देभ्यः टापु प्रत्ययः भवति इति अस्माभिः पूर्वं पठितं तस्य अपवादः एषः अजाद्यदष्टाप् इति सूत्रस्य अपवादः तर्हि तत्र किं भवति प्रथमवयोवाचिनः अदन्तात् स्त्रियां ङीप् स्यात् स्त्रितो विवक्षायां ङीप् प्रत्ययः स्यात् कुमारशब्दः प्रथमवयोवाची अस्ति
कुमारशब्दात् तत्र किं भवति कुमारशब्दात् अनेन सूत्रेण ङीपु प्रत्ययः भवति अनेन सूत्रेण ङीपु प्रत्ययः भवति कुमारशब्दः प्रथमवयोवाची अस्ति तत्र कथं भवति कमु कान्तौ इति कमु कामौ कान्तौ इति धातोः निष्पन्नः शब्दः अयं कामयते भोगान् इति कुमार इति शब्दः कामयते भोगान् इति तत्र कुमारशब्दः इति निष्पन्नः भवति अत्र अस्ति वा इति पश्यामः न अस्तु तत्र एवमस्ति कामयते भोगान् इत्यर्थे कमु कान्तौ इति धातोः अयं निष्पन्नः शब्दः कमेः किच्छोपधायाः इति उणादिसूत्रमस्ति कमेः किच्छोपधायाः इति तत्र सूत्रं तेन सूत्रेण आर इति प्रत्ययः भवति तत्र एवमस्ति कमु कान्तौ इति अस्ति केवलं कौतुकार्थं वदन् अस्मि तत्र किम् अस्ति कमु इति अस्ति कमु कान्तौ इति अस्ति तस्मात् आर इति प्रत्ययः भवति आर इति प्रत्ययः भवति आर इति प्रत्ययः भवति तत्र पुनः तत्र उपधा तस्य उपधा कम इत्येव भवति कमु इति अस्ति चेदपि धातोः प्रयोगे तु तत्र किं भवति कम इति भवति कम आर पुनः तत्र उपधा अस्ति अकारः अनेनैव सूत्रेण तत्र उपधायाः अकारस्य स्थाने उकार आदेशः भवति तर्हि किं भवति कु म इति भवति आर इति भवति मिलित्वा एवं कुमारशब्दः निष्पद्यते तत्र सूत्रमस्ति कमेः किच्छोपधायाः इति सूत्रमस्ति कमेः किच्छोपधायाः इति सूत्रं तेन सूत्रेण तत्र किं भवति एवं कुमार इति शब्दः निष्पद्यते कुमारशब्दः अनेन एवं निष्पद्यते तस्मात् पुनः अनेन कुमारशब्दः आगतः कुमारशब्दात् पुनः अनेन सूत्रेण ङीपु प्रत्ययः भवति ङीपु प्रत्ययः भवति चेत् तत्र ङीपु प्रत्यये पुनः गकारपकारयोः लोपे कु मार इति भवति इ इति भवति यस्य इति च इति अकारलोपः अकारलोपे सति कुमारी इति भवति कुमारी इति भवति तस्मात् सुप्रत्ययस्य लोपे कुमारी इति शब्दः अत्र निष्पद्यते प्रथमा एकवचनम् एवं भवति कुमारी इति शब्दः इति तस्य उदाहरणम् एतावदेव अस्ति तत्र पुनः एवम् अग्रे गच्छामः वयं तत्र इतोपि तत्र एकं वार्तिकम् अस्ति वयसि अचरम इति वाच्यम् इति अर्थात् सूत्रकारस्य व्याख्यानानुसूत्रकारस्य काले प्रथमवयोवाची कुमारशब्दः अथवा तादृशार्थे वर्तमानाः अन्ये शब्दाः तेभ्यः ङीपु प्रत्ययः इति आसीत् वार्तिककारः इतोपि तत्र विस्तारं करोति वयसि प्रथमे इति न वयसि अचरम इति वाच्यम् इति वदति अचरम इत्युक्ते तत्र आहत्य त्रय कौमारं यौवनं जरा तर्हि अचरम इति वयसि अचरमे अचरम इत्युक्ते चरमं त्यक्त्वा इत्युक्ते जरां त्यक्त्वा कौमारं यौवनम् इति उभयोरपि वयोवाचिनः अकारान्तशब्दाः तेभ्यः स्त्रियां ङीप् स्यात् इति तस्य वार्तिकस्य अर्थः अचरमे वयसि ङीप् इति वाच्यं चरम इति अन्त्यात् भिन्नं तदेव अचरम अन्त्यात् भिन्नम् इत्युक्ते तत्र कः अर्थः भवति तत्र चरमम् अन्त्यं वयः तद्भिन्नम् अचरमम् प्रथमे इत्यपनीय अचरमे इति वक्तव्यम् इत्यर्थः इति वार्तिकस्य अर्थः प्रथमे वयसि प्रथमे इति अस्ति तर्हि प्रथमे इत्यस्य स्थाने
अचरमे इति वक्तव्यम् इति। इत्युक्ते प्रथमवयोवाचिनः द्वितीयवयोवाचिनः तत्र अतन्तेभ्यः स्त्रियां ङीप् स्यात् इत्यर्थः। इत्युक्ते बाल्यं कौमारमपि तत्र अन्तर्भवति, यौवनमपि यौवनवाचकशब्देभ्यः अपि किं भवति, अकारान्तशब्देभ्यः अपि स्त्रीत्व विवक्षायां ङीपु प्रत्ययः भवति इति वाच्यम्। अनयोः द्वितीयवयसि अप्रसिद्धत्वादाह। कारण तत्र तत्र अयं शब्दः एवमस्ति, अनयोः तत्र एवं द्वितीयवयसि अप्रसिद्धत्वादाह। तत्र प्रसिद्धं नास्ति अयं शब्दः। तेन कारणेन तत्र उदाहरणद्वयं दत्तमस्ति। कौ शब्दौ? वधूटी इति शब्दः, चिरण्डी इति शब्दः। एतौ शब्दौ द्वितीयवयसि अप्रसिद्धत्वात्, अर्थात् एतयोः द्वयोः शब्दयोः अर्थः वस्तुतः यौवनम् इति अस्ति, तत् प्रसिद्धं नास्ति। तेन कारणेन आचार्यः तस्य अर्थमपि दत्तवान्। तत्र वधूट चिरण्ट शब्दौ यौवनवाचिनौ इति अर्थात् तत्र दत्तमस्ति सूत्रे, एतदपि दत्तम्। अयम् उदाहरणद्वयं वधूटी चिरण्डी। तर्हि कः अर्थः एतयोः शब्दयोः? वधूट चिरण्ड शब्दौ कमर्थं द्योतयति? यौवनवाचिनौ इति अस्ति। यौवनवाचिनौ इति अस्ति, यौवनं द्योतयति। तत्र कः शब्दः? वधूटी इति शब्दः अस्ति, अनन्तरं चिरण्ड इति शब्दः अस्ति। द्वितीय यौवनं सूचयति। तेन कारणेन अत्र यौवनं सूचयति इति कृत्वा अत्र वयसि प्रथमे इति सूत्रेण ङीपु प्रत्ययः तु न भवति, द्वितीयवयोवाची अस्ति। तस्मात् इदं वार्तिकम्। तत्र किमस्ति? अनेन सूत्रेण तत्र उभयत्रापि तत्र किं भवति? ङीपु प्रत्ययः भवति। वधूट इति शब्दः, वधूट इति शब्दात् अनन्तरं चिरण्ड इति शब्दात् शब्दद्वयं तत्र दत्तमस्ति। तत्र पश्यामः, तत्र किमपि नास्ति, एतद् प्रक्रिया इति बहु सरला। वधूट इति शब्दः, वधूट इति शब्दः, तस्मात् किं भवति? वधूट इति शब्दात् अनेन सूत्रेण ङीपु प्रत्ययः भवति। एवमेवं भवति। तत्र यस्य इति च इति अकारलोपः, तर्हि वधूटी इति प्रातिपदिकं भवति, तस्मात् सुप्रत्यये वधूटी इति भवति। एवमेवं चिरण्ड इति शब्दः, चिरण्ड इति शब्दः भवति। चिरण्ड इति शब्दादपि एवमेवं ङीपु प्रत्ययः भवति। तर्हि चिरण्डी, चिरण्ट इति शब्दः अस्ति खलु, चिरण्ट इति अस्ति, एवमस्ति। तस्मात् ई इति भवति, तर्हि चिरण्टी इति भवति। जानन्ति, चिरण्टी इति भवति, सुप्रत्यये चिरण्टी इति शब्दः भवति। युवती इत्यर्थः। वधूटी चिरण्टी इति युवती इत्यर्थे अनयोः शब्दयोः प्रयोगः एवमस्ति। अग्रे वयं गच्छामः। तत्र एकं दलप्रयोजनं, पदप्रयोजनं तत्र प्रतिपादयति। पश्यतु, अतः किम् इति। अत्र वयसि प्रथमे इति सूत्रे, अनन्तरं वार्तिके च तत्र अतः इति अकारान्तशब्देभ्यः इति किमर्थम् उक्तम् इति अस्ति। प्रथमे वयसि प्रथमे इत्यत्र कथमासीत्? तत्र अदन्तेभ्यः इति अस्ति खलु सूत्रार्थे। प्रथमवयोवाचिनः अदन्तात् स्त्रियाम् इति अस्ति। तर्हि अतः इति अदन्तात् इति किमर्थम् इति तस्य प्रयोजनं दर्शयति। तत्र प्रत्युदाहरणं शिशुः इति शब्दः दत्तः। शिशुः इति
शिशुशब्दस्य कः अर्थः? शिशुशब्दः प्रथमवयोवाची अस्ति। शिशुशब्दः प्रथमवयोवाची अस्ति, परन्तु किं नास्ति? प्रथमवयोवाची अस्ति चेदपि तत्र किं नास्ति? अकारान्तत्वं नास्ति। प्रथमवयोवाची अस्ति, परन्तु अतत्त्वं नास्ति। तेन कारणेन तत्र नीपु प्रत्ययः न भवति इति कृत्वा तत्र व्यावृत्तिनिमित्तम् अन्य अन्तेभ्यः अकारेतर अन्तशब्देभ्यः तत्र ह्रस्व अकारं विहाय अन्येषां व्यावृत्तिनिमित्तं तत्र सूत्रे अतः इति पदं, तेन शिशुः इति शब्दः भवति। अग्रे कन्या इति शब्दः भवति। कन्या इति कन्या कन्या इति शब्दः अपि प्रथमवयोवाची अपि भवितुमर्हति, द्वितीयवयोवाची अपि भवितुमर्हति। सामान्यतः प्रथमवयोवाची कन्या इति उच्यते। कन्या अस्ति, तदनन्तरं यौवनं युवती इति भवति। तर्हि कन्या इति शब्दात् वस्तुतः नीपु भवितुमर्हति। प्रथमवयोवाची अस्ति। कन्या इति शब्दः प्रथमवयोवाची अस्ति, तर्हि तस्मात् नीपु भवितुम् अर्हति, परन्तु न भवति। तत् कथम् इत्युक्ते पाणिनेः प्रयोगः तत्र ज्ञापकमस्ति तस्य कृते। आचार्यः कन्या शब्दं तापन्तम् इत्येव प्रयोगः, कन्यायाः कनीन च इति सूत्रम्। तत्र अग्रे यत् सूत्रम् आगच्छति, कन्यायाः कनीन इति सूत्रं वयम् अग्रे पठामः, परन्तु इदानीम् अत्र केवलम् आचार्यस्य प्रयोगं दर्शयितुम् इदं सूत्रम् अत्र उद्धृतमस्ति। कन्यायाः कनीन इत्यत्र कन्या शब्दः आकारान्तशब्दः, तापन्तशब्दः उक्तः अस्ति। कन्या कन्या इति आकारान्तशब्दः, तापन्तशब्दः, तेन तत्र नीपु प्रत्ययः न भवति। अत्र निपातनमस्ति। अत्र निपातनेन निपातनबलात् आचार्यस्य प्रयोगसातुत्वम् अस्ति। तस्य निपातितम् अस्ति। कन्यायाः कनीन च इति निर्देशात् तत्र किं भवति? कन्या शब्दः प्रथमवयोवाची अस्ति चेदपि ततः नीपु प्रत्ययः न भवति, तापन्तशब्दः भवति, कन्या इति शब्दः भवति। तत्र एवं तस्य विवरणं दत्तं। कन्यायाः न इति तत्र तस्य आशयः एषः। आचार्यस्य प्रयोगेण तत्र निपातितमस्ति। प्रयोगः तत्र प्रमाणम् इति तावत् एतस्य सूत्रस्य वयसि प्रथमे इति सूत्रम् अत्र विवृतं। तदनन्तरं पुनः वयम् अग्रे गच्छामः। द्विकोः इति अग्रिमं सूत्रम्। द्विकोः इति अग्रिमं सूत्रम्। द्विकोः इति सूत्रम् पश्यतु, एकपदं सूत्रम् द्विगोः इति अस्ति। नीपु प्रत्ययः विधीयते अनेन सूत्रेण। नीपु प्रत्यय विधायकं सूत्रम्। तर्हि अत्र नीप् इति अनुवर्तते। नीप् इति अनुवर्तते कस्मात् सूत्रात्? ऋण्येभ्यो नीप् इति सूत्रात् नीप् इति अनुवर्तते। अनुपसर्जनात् इति तु अधिकारः अस्ति एव। स्त्रियाम् अनुपसर्जनात् इति अन्य अधिकाराः अपि भवन्ति। द्विगु इति भवन्तः जानन्ति, कर्मधारय भेदः द्विगुः इति अस्ति। समासः द्विगु समासः, संख्यापूर्वो द्विगुः इति अस्ति। द्विगु समासः अस्ति यत्र संख्यापूर्वत्वं भवति। संख्यापूर्व कर्मधारय भेदः, संख्यापूर्वत्वं यत्र भवति तादृशं तत्र संख्यापूर्वो द्विगुः इति सूत्रं। द्विगु समासः तत्र एवमस्ति। द्विगुसंज्ञकात् प्रातिपदिकात्, यस्य प्रातिपदिकस्य द्विगुसंज्ञा अस्ति, द्विगुसंज्ञकात् प्रातिपदिकात् स्त्रियां नीपु प्रत्ययः भवति इति अस्ति।
द्विगुसंज्ञकात् प्रातिपदिकं, यस्य प्रातिपदिकस्य द्विगुसंज्ञा अस्ति तस्मात् प्रातिपदिकः स्त्रीत्व विवक्षायां ङीपु प्रत्ययः भवति इति अस्ति। तर्हि तत्र सिद्धान्तकौमुदी अत्र पञ्चपूली दशपूली इति सिद्धान्तकौमुद्याम् अस्ति। अदन्तात् द्विगोः ङीपु स्यात्, अदन्तात् द्विगोः ङीपु स्यात् इति। तर्हि तत्र कः अर्थः तस्य तत्र स्पष्टमस्ति। अकारान्तशब्देभ्यः अकारान्त द्विगुसंज्ञकात् अदन्तात् प्रातिपदिकात् द्विगुसंज्ञकम् अनन्तरम् अकारान्तप्रातिपदिकं तस्मात् किं भवति तत्र अकार अदन्तात् द्विगोः ङीपु स्यात् इति उक्तं। तर्हि अकारान्त द्विगु त्रिलोकशब्दः अस्ति। त्रिलोकशब्दः तत्र दत्तः तिलोगी इति उदाहरणम्। त्रयाणां लोकानां समाहारः इति अस्ति विग्रहवाक्यं। त्रयाणां लोकानां समाहारः इति विग्रहे तद्धितार्थ उत्तरपद समाहारे च इति सूत्रेण तत्र संख्यापूर्वत्वमस्ति इति कृत्वा तत्र द्विगुसमासः भवति। तद्धितार्थ उत्तरपद समाहारे च इति तत्र सूत्रम्, तत्र समासविधायकं सूत्रम्। तद्धितार्थ उत्तरपद समाहारे च इति सूत्रेण तत्र किं भवति द्विगुसमासः समसंख्यापूर्व इति द्विगुसमासः भवति। तत्र पुनः एवमस्ति। तर्हि त्रिलोक इति भवति शब्दः। त्रयाणां लोकानां समाहारः त्रिलोक इति शब्दः अस्ति। तर्हि अत्र सूत्रं द्विगुसमासः अस्ति। अत्र अयं द्विगुसमासः त्रयाणां लोकानां समाहारः। तर्हि द्विगोः इति अकारान्तशब्दः अस्ति। द्विगोः इति सूत्रेण ङीपु प्रत्ययः, ङीपु प्रत्यये अनुबन्धलोपे इ इति अवशिष्यते। तर्हि तत्र अनन्तरं यस्य इति च इति अकारलोपः, तर्हि त्रिलोकी इति भवति। त्रिलोकी इति प्रातिपदिकं भवति। यस्य इति अकारलोपे त्रिलोकी इति प्रातिपदिकं भवति। तस्मात् सुप्रत्ययः, सुप्रत्ययस्य लोपे तत्र त्रिलोकी इति प्रथमः एकवचनं भवति। त्रयाणां फलानां समाहारः इति अस्ति। त्रयाणां फलानां समाहारः भवति। किं भवति? मूलपदं किं भवति यदि समासः भवति चेत्? त्रिफला त्रिफला इति भवति खलु? तर्हि अत्रापि द्विगुसमासः अस्ति। अत्रापि द्विगुसमासः अस्ति। तर्हि अत्र किं भवितुम् अर्हति? त्रिफली इति भवितुम् अर्हति। कारणम् अत्रापि द्विगुसमासः अस्ति। द्विगुसमासः अस्ति चेत् तत्र किं भवितुम् अर्हति? अत्र ङीपु भवितुम् अर्हति, परन्तु न भवति। किमर्थं? तत्र त्रिफलशब्दः अजादिगणे पठितः। अजादिगणशब्दस्य गणपठितशब्दे सर्वोपादाः भवन्ति तत्र। तेन तत्र किं भवति? तत्र अजाद्यतष्टाप् इति भवति। किमर्थम् इत्युक्ते तत्र गणपाठे अयं शब्दः तत्र दत्तः अस्ति। गणपाठे अस्ति अयं शब्दः। पश्यामः। अजादिगणे अयं शब्दः स्यात्। तत्र दृश्यते। एवमस्ति, पश्यतु। संभस्त्राजिनशणपिण्डेभ्यः फलात् इति किमपि अस्ति तत्र। अत्र न दृश्यते, अजादिगणे अस्ति इति अत्र आचार्यः प्रतिपादयति। अस्तु, अजादिगण अन्तर्गतः शब्दः एषः इति आचार्यस्य मतम्। अजादिगणपठितशब्दः एषः इति कृत्वा अजादित्वाद् त्रिफला
इति भवति। अजादित्वाद् त्रिफला अजादिगणपठितशब्दः अस्ति इति कृत्वा तत्र किं भवति टाप् प्रत्ययः भवति। त्रिफलशब्दात् टाप् प्रत्ययः भवति। इति कथं शब्दः भवति त्रिफला इति शब्दः भवति। टाप् प्रत्यये सति एवं भवति त्रिफला इति। तस्मात् सुप्रत्यये एवं अपरः शब्दः अपि अस्ति तत्र त्रयाणाम् अनीकानां समाहारः। त्रयाणाम् अनीकानां समाहारः इति। अनीकानां समाहारः इति सेना अस्ति। अनीकशब्दस्य अर्थः सेना इति अस्ति। त्रयाणाम् अनीकानां समाहारः त्र्यनीक इति शब्दः भवति। अत्रापि एवमेव। एवं त्र्यनीक इति शब्दः भवति। तस्मात् टाप् प्रत्ययः भूत्वा तत्रापि एवमेवं त्र्यनीका इति भवति। त्रिनीका इति भवति। त्रिनीका सेना इति अस्ति। तत्र त्र्यनीका सेना इति। एवं तत्र त्रयाणाम् अनीकानां समाहारः इति। एतत् सर्वं मनोरमायाम् अस्ति। तत्र ननु त्रिफला त्रिनीका इत्यत्रापि ङीप् प्राप्नोति इत्यत आह अजादित्वाद् अत्र भवन्तः द्रष्टुं शक्नुवन्ति। पश्यतु अत्र एतत् सर्वम् अत्र मया प्रतिपादितविषयाः अत्र सर्वमस्ति। ननु त्रिफला त्रिनीका इत्यत्रापि ङीप् प्राप्नोति इत्यतः आह अजादित्वात् त्रिफला त्रिनीका इति भवति इति शेषः। त्रयाणां फलानां समाहारः इति त्रयाणाम् अनीकानाम् इति च विग्रहे तद्धितार्थ इति दिगु तत्र एवमेव। अनीकशब्दः ऐन्द्र वायवाग्रत्वे शुकाग्रत्वे अग्रायणाग्रत्वे च वर्तते इति त्रिनीकाधिकरणे मीमांसकाः। तस्य अन्य अर्थः अस्ति इति मीमांसकमतमस्ति। एनिवे तत्र सामान्यतः अनीकशब्दस्य सेना इत्यर्थे तत्र प्रयुज्यते। परन्तु अत्र ऐन्द्र वायवाग्रत्वे शुकाग्रत्वे अग्रायणाग्रत्वे च वर्तते इति त्रिनीकाधिकरणे यागसम्बन्धी विषयः इति तत्र मीमांसकानां मतम्। अस्तु अग्रे गच्छामः। तर्हि एतेन द्विकोः इति सूत्रस्य विवरणम् अत्र समाप्तम्। एतावदन्तात् द्विकोः ङीप् स्यात् त्रिलोकी अजादित्वात् त्रिफला त्रिनीका सेना इति अस्ति। अग्रे अपरिमाण विस्ताचित कंबल्येभ्यो न तद्धितलुकि इति अग्रिमं सूत्रम्। अग्रिमं सूत्रं किञ्चित् दीर्घमस्ति। किमस्ति? अपरिमाण विस्ताचित कंबल्येभ्यः इति अस्ति। तत्र किं किम्? अपरिमाण विस्ताचित कंबल्येभ्यो न तद्धितलुकि। अत्र ङीप् निषेधः क्रियते। अत्र ङीप् निषेधः अस्ति। केभ्यः? अपरिमाण परिमाणेतर परिमाण भिन्न अपरिमाण इति। अपरिमाणान्त अर्थात् परिमाणवाची भिन्न परिमाणवाची शब्दात् भिन्न शब्द अन्तेभ्यः अर्थात् यस्य प्रातिपदिकस्य अथवा शब्दस्य अन्ते परिमाण भिन्न शब्दः भवति। अपरिमाण भिन्न शब्देभ्यः तथा विस्त आचित कंबल्य एते शब्दाः अन्ते भवन्ति अथवा एतेभ्यः शब्देभ्यः च तत्र एते अन्ते भवन्ति तादृश द्विगु अपरिमाणान्त द्विगु विस्तान्त द्विगु अचितान्त द्विगु कंबल्यन्त द्विगु। द्विगु समासः तत्र अन्ते कारणं समासे तु
पूर्वपदम् उत्तरपदम् इति द्वयं भवति। तर्हि उत्तरपदम् अपरिमाण परिमाणेतर परिमाणवाचकशब्देतर बिस्त इति शब्दः अन्ते भवति। अन्यथा पुनः कः शब्दः अचित् चित्त इति शब्दः भवति। आचित इति शब्दः भवति। बिस्त आचित कम्बल्य इति एवं त्रयः शब्दाः। एते यदि अन्ते भवन्ति तर्हि तादृशेभ्यः प्रातिपदिकेभ्यः तादृशेभ्यः दिकुसमास प्रातिपदिकेभ्यः किं भवति ङीप् प्रत्ययः न भवति इति सूचितम्। कारण दिकुसमासे दिगोः इति सूत्रेण दिकुसमासात् ङीप् प्रत्ययः विहितः। तस्य कुत्रचित् अपवादरूपेण निषेधः विधीयते अनेन। तर्हि तादृशसन्दर्भे तत्र पूर्वेण ङीप् प्राप्तः प्रतिषिध्यते इति अस्ति। अत्र पूर्वेण ङीप् प्राप्तः प्रतिषिध्यते। अत्र पूर्वेण इत्युक्ते दिगोः इति सूत्रेण। अपरिमाणान्तात् दिगोः बिस्त आचित कम्बल्यान्तात् च तद्धितलुकि अनन्तरं तद्धितप्रत्ययः भवति। तत्र तद्धितप्रत्ययस्य लुक्लोपः भवति चेत् तत्र विशेषनियमः किमस्ति तद्धितलुकि दिगुसमासः भवति ङीप् न भवति। तत्र यदि तद्धितप्रत्ययस्य तत्र लुक्लोपः अस्ति चेत् इति तदपि अस्ति। सर्वत्र न भवति। तद्धितप्रत्ययः भवति तद्धितप्रत्ययस्य किं भवति चेत् लुक्लोपः भवति चेत्। परिमाणम् इत्युक्ते किमस्ति सर्वतो मानं परिमाणं परिमाणमिति अस्ति। तत्र परिमाणवाचकः शब्दः बस्तादीनां परिमाणार्थं तत्र सर्वत्र अपरिमाण बस्त इत्यादयः शब्दाः अपि परिमाणवाचकाः एव सन्ति। परन्तु तेषां प्रयोगे भवति तद् दर्शयितुमेव तेषां शब्दानां विशेषतया तत्र बस्ता इति शब्दस्य तत्र स्वीकारः कृतः। अपरिमाणान्तात् सिद्धान्तकौमुदी अपरिमाणान्तात् विस्ताद्यन्तात् च दिगोः ङीप् न स्यात् तद्धितलुकि सति इति तत्र सूत्रस्य अर्थः दत्तः। पश्यामः प्रथमम् उदाहरणं पश्यामः। तत्र एवमस्ति पञ्चाश्वा इति शब्दः। पञ्चाश्वा इति शब्दः प्रथमम् उदाहरणं तत्र पञ्चभिः अश्वैः क्रीता इत्यर्थे पञ्चाश्वा इति शब्दः कापि स्वीकृता पुरातनकालस्य उदाहरणमस्ति। तर्हि तस्याः कृते तत्र पञ्च अश्वाः दत्ताः। तर्हि पञ्चभिः अश्वैः क्रीता किञ्चित् कमपि भवितुमर्हति। तत्र महिला बालिका इत्येव तथार्थः नास्ति। तत्र मूल्यवत् तादृश अन्यत् किमपि भवितुमर्हति। अस्तु। तर्हि तत्र तद्धितार्थ उत्तरपदसमाहारे च इति तत्र दिगुसमासः भवति। प्रातिपदिकत्वात् तत्र सुबोधातुप्रतिपदिकयोः इति सूत्रेण सुपः लुक् भवति। तर्हि किं किं भवति एकवारं वयं पश्यामः। दिगुसमासः भवति। तर्हि कः शब्दः भवति पञ्चन अश्व पञ्जन पञ्चभिः इति अस्ति खलु। पञ्चभिः भिस् पञ्जन अश्व प्रत्ययः पञ्चभिः अश्वैः क्रीता इत्यर्थे अश्वभिस् इति भवति। समासः भवति तद्धितार्थ उत्तरपद समाहारे च इति तत्र वार्तिक तत्र सूत्रेण समासः भवति।
समासोत्तरं तत्र किं भवति समासोत्तरं तत्र सुबोधातु प्रातिपदिकयोः इति सूत्रेण तत्र लुक् लोपः भवति सुपः लोपः भवति तर्हि तत्र किं भवति पंचन अश्व पंचन अश्व पुनः किं भवति ठक् न लोप प्रातिपदिकान्तस्य इति तत्र एतद् भवति खलु नकारस्य लोपः भवति खलु आम् पञ्चाश्व इति भवति इति भवति पञ्चाश्व इति भवति तर्हि तत्र इदानीम् अग्रे गच्छामः एतेन तत्र पञ्चाश्व शब्दः भवति तत्र अर्धादगोपुच्छ संख्या परिमाणात् ठक् इति अधिकारः भवति तत्र तेन क्रीतम् इति तेन क्रीतम् इत्यर्थे तत्र किं भवति कः प्रत्ययः भवति ठक् प्रत्ययः भवति अयं प्रत्ययः भवति एतत् सर्वम् अस्माभिः पठितमस्ति कुत्र तद्धिते अद्यते अस्माभिः पठितमस्ति पञ्चाश्व ठक् इति प्रत्ययः भवति ठक् प्रत्ययः भवति चेत् अद्यर्धपूर्वात् तत्र दिगोर्लुकसंज्ञायाम् इति सूत्रेण तत्र किं भवति एतस्य ठक् प्रत्ययस्य लोपः भवति एतत् अत्र स्यात् सर्वं स्यात् अत्र पश्यन्तु तत्र किमस्ति तत्र पश्यतु ठक् प्रत्ययः तत्र पञ्चभिः अश्वैः क्रीतेति विग्रहे तद्धितार्थ इति दिगु आर्हादगवपुच्छ संख्या परिमाण ठक् इति अधिकारः तेन क्रीतम् इत्यर्थे ठक् अद्यर्थपूर्वात् दिगोर्लुकसंज्ञायाम् इति तस्य लुक् पश्यतु अत्र लुक् लोपः भवति एतावत् पर्यन्तम् अस्ति एतावत् पर्यन्तम् अत्र सर्वाणि सूत्राणि अत्र दत्तानि सन्ति बालमनोरमां भवन्तः पश्यन्तु अत्र कथं तद्धित लुक् भवति इति तत्र अस्ति तेन इदानीं तद्धित प्रत्ययः ठक् इति प्रत्ययस्य लोपः भवति तर्हि लोपः भवति चेत् तत्र पञ्चाश्व इत्येव भवति पञ्चाश्व इति भवति तत्र पश्यतु इदानीं किं किम् अस्ति द्विगुसमासः अपरिमाणान्तशब्दः परिमाणवाचकः शब्दः अत्र नास्ति अनन्तरं तद्धित प्रत्ययः अत्र अस्ति ठक् तस्य लुक् लोपः अपि जातः अस्ति तर्हि तद्धित लुक् अस्ति अपरिमाणान्त द्विगुसमासः अस्ति तर्हि तस्मात् परस्य तत्र तस्मात् किं न भवति इति उक्तं वस्तुतः अत्र द्विगुसमासः अस्ति इति कृत्वा ङीपु प्रत्ययः भवितुम् अर्हति द्विगुसमासः अस्ति इति कृत्वा ङीपु प्रत्ययः भवितुम् अर्हति परन्तु अनेन सूत्रेण अत्र ङीप् निषिध्यते अनेन सूत्रेण ङीप् निषेधः अपरिमाण विस्ताचित कम्बल्येभ्यो न तद्धित लुकि इति सूत्रेण अत्र किं भवति अत्र एतस्य लोपः एतस्य निषेधः क्रियते ङीप् प्रत्ययस्य तर्हि तत्र पुनः किं भवति निषेधः क्रियते चेत् अकारान्तशब्दः टाप् प्रत्ययः भवति टाप् प्रत्ययः भवति अजाद्यतश्टाप् इति सूत्रेण तर्हि तेन किं भवति पञ्चाश्वा इति भवति पञ्चाश्वा इति भवति टकारपकारयोः लोपः आ इति अवशिष्येत यस्य चेत् अकारलोपः पञ्चाश्वा इति प्रातिपदिकं तस्मात् पञ्चाश्वा सुप्रत्यये अप्तस्य लोपे पञ्चाश्वा इति शब्दः तत्र निष्पद्यते एव एतानि उदाहरणानि तत्र पश्यतु तत्र अपरिमाणसूत्रार्थः दृष्टः अस्माभिः अपरिमाणान्त विस्ताद्यन्त च इति तदनन्तरम् एतत् सर्वं प्रतिपादितं मया
तदनन्तरं पुनः अग्रे गच्छामः तर्हि लुक् लोपः भवति एतावत्पर्यन्तम् अस्ति। इदानीम् अन्य उदाहरणानि वयं श्वः पश्यामः। इदानीम् एतेन सह वयम् अत्र तिष्ठामः। शान्तिमन्त्रेण अलङ्कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः।